पठामः। भवतु मङ्गलं मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तः कौमुदी विरच्यते। एवञ्च गतदिवसे अस्माभिः नलोपोनयः इति सूत्रस्थः विचारः कृतः। तस्मान्नुडचि इत्यत्र च विचारः प्रचलति। अब्राह्मणः इति प्रयोगः साधितः नलोपोनयः इत्यस्य। तत्र अचिपरे नाम अस्मात् नयः पारे यदि अच् भवति तदा तत्र अजादेः नाम नयः परः यः अजादिः तस्य नुडागमः भवति इति कथ्यते। तस्मान्नुडचि इत्यनेन गुप्तनकारात् नयः उत्तरस्य अजादेः नुडागमः स्यात् इति हि तदर्थः। अनश्वः इति प्रयोगः सिद्ध्यति। तत्र व्याख्यात्रा काचित् पंक्तिः उक्ता अनश्व इति। ततः अग्रे समासे सति नयः नकारस्य लोपे तत्परिशिष्टाकारस्य नुटु टकारः इति उकारः उच्चारणार्थः। अस्यां पंक्तौ टकारः इति उकारः उच्चारणार्थः इत्यादि सर्वं सम्यक्, चिन्ता नास्ति। परन्तु पूर्वं यदुक्तं समासे सति नयः नकारस्य लोपे, समासः यदा कृतः तदा नकारस्य लोपे तत्परिशिष्टस्य अकारस्य नाम तस्य अवशिष्टः यः अकारः तस्य नुट् इति पंक्तिः न युज्यते। अशुद्धा एषा पंक्तिः अस्ति, सिद्धान्तविरुद्धा वर्तते। यतोहि अ इत्यस्य एव नुट् भवेत् नाम नयः अ इति यः लब्धः तस्य एव यदि नुट् स्यात् तर्हि टित्वात् सः आद्यावयवः स्यात्। तर्हि तु न अश्व न अश्व सवर्णदीर्घद्वारा नाश्व इति प्रयोगः स्यात्। अपेक्षितः प्रयोगः अनश्वः। अतः एषा पंक्तिः सिद्धान्तविरुद्धा वर्तते, प्रकृते नियमविरुद्धा च वर्तते। अत्र एषा पंक्तिः कथं परिष्करणीया इति चेत् समासे सति नयः नकारस्य लोपे ततः परस्य अजादेः नुट् भवति इति, अथवा अश्व इत्यस्य अकारस्य नुट् इति वा कथनीयं, तदा वा संगतिः भवति इत्यर्थः। तदा परं टित्वात् आद्यावयवः इत्यादि सर्वं संगच्छते। अपि च नागेशपङ्क्तिः या एतेन अत्र अनुकृता नाम नुक्तु न कृतः नमुटुप्रसङ्गात्, तस्याः पङ्क्तेः समन्वयनम् एवं कर्तव्यं। नाम प्रकृते नयः नुक् विधानं तु न कृतम् इति एवं रीत्या। नाम तस्मान्नुगचि इति यत् अस्माभिः ह्यः आरब्धः आसीत् विचारः, तथा न अत्र नुकः चर्चा न कर्तव्या। अत्र एवं अस्य वाक्यस्य आशयः ज्ञातव्यः। नाम नयः नुक् तु न विहितः, यतः नयः नुका अपि तत्र मध्ये न अश्व अनश्व इति भवति स्म खलु, परन्तु सः तु न कृतः। कुतः? यदि नुक् क्रियेत तर्हि गमो ह्रस्वादधिगमो नित्यम् इत्यनेन गमन्तत्वात् तत्र नुमुट् स्यात्। तेन पुनः मध्ये अन्यः अपि एकः न वर्णः श्रूयेत। तेन अन्नश्वः सन्नच्युतः अथवा तस्मिन् इति निर्दिष्ट इत्यादिषु यथा न द्वयं श्रूयते तद्वदत्रापि न द्वयं श्रूयेत, अन्नश्वः इति प्रयोगः स्यात्। अतः अस्य नागेशपङ्क्तेः इत्थं समन्वयनं कर्तव्यं। प्रकृते नुग् नाम अदन्त नाम नयः नुक् न विहितः, तेन नुमुटापत्तिः नाम नुमुटः प्राप्तिः अपि स्यात् इति नागेशपङ्क्तेः एवं समन्वयनं कर्तव्यम्। अस्तु, तर्हि
व्याख्यागतां पंक्तेः असंगतेः शंकाम् अथवा संगति अस्ति वा न वा इति विज्ञाय शंकाञ्च परिहृत्य नागेशपङ्क्तेः व्याख्यागतां नागेशपङ्क्तिं स्पष्टीकृत्य इदानीं वयं प्रकृते विचारान्तरं प्रविशामः। एतावान् विषयः स्पष्टः चेत् अस्तु। किमिति किमिति किं किं पुनः पृच्छ्यताम्? अत एव नूडागमः कृतः। तदपि कस्य? अजादेः कृतः। नयः परः यः अजादिः तस्य कृतः इत्यर्थः। एवं खलु? स्पष्टम्? अस्तु। अग्रे कश्चन विचारः, कश्चन पूर्वपक्षः। ननु उत्तरे कर्मणि अविघ्नम् अस्तु, उत्तरे कर्मण्यविघ्नमस्तु, उत्तरे कर्मणि अविघ्नम् अस्तु इति क्वचित् किमपि वाक्यं कश्चन प्रयोगः, काव्यादिषु वा वाङ्मये वा व्यवहृतः कश्चन प्रयोगः। उत्तरे कर्मणि अविघ्नम् अस्तु, तत्र अविघ्नम् इति प्रयोगः कृतः वर्तते। तत्र कथयति अविघ्नम् इत्यादौ विघ्नानाम् अभावः इत्यर्थे, उत्तरकर्मणि अविघ्नम् अस्तु इत्यत्र प्रयुक्तः यः प्रयोगः अविघ्नम् इत्यादौ विघ्नानाम् अभावः इत्यर्थे नञ् तत्पुरुषे, यदि नञ् तत्पुरुषः अत्र क्रियते नाम नञ् तत्पुरुषः अत्र उच्यते, यथा अस्माभिः अब्राह्मणः इत्यादिषु नञ् तत्पुरुषः एव उक्तः, अनश्वः इत्यादौ अपि नञ् तत्पुरुषः एव अस्ति नञ् इत्यनेन। अनश्वः इत्यत्र नूडागमः, अब्राह्मण इत्यत्र नूडागमः न, कुतः? अजादिपरकत्वाभावात्। तर्हि प्रकृते अविघ्नम् इत्यादौ नयः परः विघ्न इति शब्दः वर्तते, अतः नूट् न भवति। अस्तु, सः तु एकः विषयः। अत्र किं कथयति? अविघ्नं नाम अस्मिन् वाक्ये उत्तरे कर्मणि अविघ्नम् अस्ति। अविघ्नम् इत्यस्य अर्थः प्रकृते विघ्नानाम् अभावः इति इत्यर्थे नञ् तत्पुरुषे सति परवल्लिङ्गत्वे अविघ्न इति स्यात्। परवल्लिङ्गविधानं द्वन्द्व तत्पुरुषयोः, परवल्लिङ्गं द्वन्द्व तत्पुरुषयोः इति खलु उच्यते। जी न, भवतः शब्दः मया सम्यक् न श्रूयते। भवतः ईर्फोन् इत्यादि स्थापितम् अस्ति वा? समीपे करोतु स्पीकर् इत्यादि। विघ्नशब्दः पुंसि खलु? विघ्नशब्दः पुल्लिङ्गे वर्तते, अतः परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः इति सूत्रं पठिष्यते, अग्रे पठिष्यते अस्माभिः, आगमिष्यति तत् सूत्रम्। तेन किमुच्यते नाम द्वन्द्वे तत्पुरुषे च समस्तपदस्य तल्लिङ्गं भवति, यल्लिङ्गं तत्र विद्यमानस्य परस्य पदस्य भवति खलु? एवं तर्हि प्रकृते अविघ्न इत्यादौ पूर्वपदमस्ति नै, उत्तरपदमस्ति विघ्न। विघ्न इति शब्दस्तु पुल्लिङ्गे, अतः अविघ्नः इति स्यात्। परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः इति शास्त्रानुसारम् अविघ्नः इति प्रयोगः स्यात्। एवं खलु? तत्र कथयति न च अर्थाभावे अव्ययीभावेन
तत्सिद्धिरिति वाच्यम्। नै अव्ययम् अस्ति खलु। अतः अव्ययं विभक्ति समीपसमृद्धिवृद्ध्यर्थाभाव अर्थात् यथा मक्षिकाणाम् अभावः निर्मक्षिकम्, तत्र तु निर इति अस्माभिः अभावाय स्वीकृतं, तद्वदत्रापि अभावाय नै इति स्वीक्रियताम्। अतः अव्ययीभावसमासे सति अविघ्नम् इति चेत्स्यति इति भवितुम् अर्हति, परन्तु एवं न वक्तव्यम् इति कथयति। न च इति न च अर्थाभावे अव्ययीभावेन तत्सिद्धिः इति वाच्यम्। कुतः? अव्ययीभावस्य निर्मक्षिकम् इत्यादौ सावकाशतया, नाम अव्ययीभावसमासस्तु निर्मक्षिकम् इत्यादौ सावकाशः अस्त्येव खलु। तत्र अभावपरकम् अव्ययं निरिति लभ्यते एव। अतः कथञ्चित् अर्थाभावे अव्ययं विभक्ति इत्यस्य प्रवृत्तिरेव न भवति। क्वचिदन्यत्र अवकाशः एव नास्ति। नयः प्रसंगे एव अव्ययीभावः प्रवर्तते इति तु नास्ति खलु। यत्र निर इति अस्ति अभाववाचकः, तत्रापि तत्र तस्य प्रवृत्तिः अस्ति एव खलु। अतः निर्मक्षिकम् इत्यादौ प्रवृत्त्या तस्य अन्यत्र सावकाशकत्वम् अस्ति एव खलु। अतः तस्मै नाम अव्ययीभावसमासाय अर्थाभाव संदर्भे इदमेकमेव स्थलमस्ति इति नास्ति। नयः संदर्भे एव तेन प्रवर्तनीयम् इति नास्ति। अतः कथयति निर्मक्षिकम् इत्यादौ सावकाशतया परत्वात् तत्पुरुषस्यैव प्रसंगा। अतः तत्र सावकाशत्वम् अस्ति तस्य कस्य अव्ययीभावः। अतः स्वकीयः अवकाशः तेन लब्धः निर्मक्षिकम् इत्यादौ, नाम निर्मक्षिकम् इत्यादौ अव्ययीभावः चरितार्थः सावकाशः वर्तते कृत्वा प्रकृतेपि तस्य प्राप्तिः न भवितुमर्हति। कुतः? यतः अत्र नै इति परत्वात् तत्प्रबाध्य प्रवर्तते। नाम परत्वात् नै तत्पुरुषः अत्र प्रवर्तते। नै तत्पुरुषः प्रकृते परत्वात् प्रसंगः वर्तते। परत्वं नाम अष्टाध्याय्याम् अव्ययीभावविधानं पूर्वम् अस्ति, तत्पुरुषविधानं परम् अस्ति। अतः परत्वात् प्रकृते तत्पुरुषः एव स्यात्। तर्हि तत्पुरुषः एव स्यात्, तर्हि कथं विघ्नानाम् अभावः अविघ्नम् इति सिद्ध्येत्? न वा? एषः विषयः कदाचित् अस्माभिः कारकप्रकरणे स्मृतः वर्तते, परन्तु स्पष्टः तु अधुना भविष्यति। भवतु तत्र काचित् आवश्यकता आगता आसीत्, कस्याञ्चित् पङ्क्तौ अस्माकं संशयः उत्पन्नः आसीत्, तदा अयं प्रसङ्गः तत्र स्मृतः आसीत्। भवतु नाम किमिति परशास्त्रत्वात् तत्पुरुषः एव स्यात् इति। निर्मक्षिकम् अत्रैव एषा यदि निर्मक्षिकम् इत्यत्र नय नास्ति खलु। नय नास्ति। तर्हि कथं तत्र नयविषये एव अस्ति। एवं निर्मक्षिकम् नय कुत्र अस्ति? अतः तत्र तु परत्वात् तस्य प्राप्तेः प्रसङ्ग एव नास्ति। एवञ्च निर्मक्षिकम् इत्यादौ सावकाशतया परत्वात् तत्पुरुषस्यैव प्रसङ्गात्, नाम तर्हि तत्पुरुषस्य एव प्रवृत्तिः स्यात्। एवं किल। परन्तु तत्पुरुषः यदि प्रवर्तेत तर्हि तु पर्वल्लिङ्गं द्वन्द्वतत्पुरुषयोः इत्यनेन सूत्रेण पर्वल्लिङ्गता अत्र स्यात्। पर्वल्लिङ्गतया अविघ्नम् इति कथं स्यात्? अविघ्नः इति खलु स्यात्। यथा अब्राह्मणः इति प्रयोगः साधितः तद्वत्। अर्थात् अनश्वः, तत्र ब्राह्मण अश्वादीनां पुल्लिङ्गतया समग्रस्यापि समस्तपदस्य पुल्लिङ्गत्वमेव भवति इति।
एवं किल? ओम। इत्यत आह अतः कथयति किम्? अर्थाभाव इति रक्षेति। पश्यतु उपरि मूलम्। अर्थाभावे अव्ययीभावेन सह अयं विकल्प्यते। तत्र कश्चन सिद्धान्तः। नाम अर्थाभावे अव्ययीभावेन, नाम अर्थाभावे यः अव्ययीभावः उक्तः, क्व अव्ययं विभक्ति समीपसंवृद्धि इत्यत्र तेन अव्ययीभावेन सह अयम्, अयं नाम अयं कः? अयं नै तत्पुरुषसमासः खलु? विकल्प्यते, नाम विकल्पः, तेन सह अस्य विकल्पः भवति। नाम अर्थाभावार्थविवक्षायां तत्र अर्थाभावः नाम कः? नाम अभावः तस्य अर्थः भवति, तत् सर्वं तत्र अर्थग्रहणं च कुतः इत्यादि सर्वम् अस्माभिः अव्ययीभावसूत्रपठनसमये स्फुटं कृतं वर्तते। अस्तु, प्रकृते बुद्धिं कुर्मः सद्यः। तत्र अभावः नाम अभावे अर्थाभावे यः अव्ययीभावः उच्यते, तत्र तस्मिन् अर्थे अयं तत्पुरुषसमासः विकल्प्यते। यतः कुतः? नाम तत्पुरुषस्य प्राप्तिः कुतः? यतः नै अस्ति, नै अस्ति अव्ययम्। अर्थाभावे अव्ययीभावस्य प्राप्तिः कुतः? यतः नै अस्ति, नै अस्ति अव्ययम्। अतः विकल्प्यते, नाम नै इति समासप्रसङ्गः यत्र, तत्र अर्थाभावः यदि विवक्षितः तर्हि अव्ययीभावः अपि भवितुमर्हति, पक्षे तत्पुरुषः अपि भवति इति। तर्हि अव्ययीभावः, तर्हि तत्पुरुषसन्दर्भे तत्र अविघ्नः इति प्रयोगः भवति। तत्र नयः अस्माभिः आरोपितत्वादिकं वा अथवा षण्णयर्थाः अपि पठिताः, तादृशं कञ्चन युक्तियुक्तम् अर्थं मनसि कृत्य अविघ्नः इति तत्पुरुषः साधयितुं शक्यते। अव्ययीभावे तु तत्र विघ्नानाम् अभावः इति अविघ्नम् इत्यपि प्रयोगः भवितुम् अर्हति, उभयथापि प्रयोगः भवति इत्यर्थः। तर्हि अविघ्नम् इति अव्ययमपि, अविघ्नः इति अव्ययेतरत् पदम् अपि। एवं खलु? एवं तर्हि प्रयोगः सिद्धः। अस्तु, प्रयोगस्तु सिद्धः, परन्तु भोः मित्रमणे, भवता अयं सिद्धान्तः कुतः उच्यते, कथम् उच्यते, किम् अत्र प्रामाण्यं, किम् अत्र विनिगमकम्, अत्र पूर्वपक्षी आक्षेपति। तर्हि तस्य अपि अत्र सिद्धान्तत्वेन उत्तरं दीयते। नाम अर्थाभावेन अयं नै तत्पुरुषसमासः विकल्प्यते इति अस्माभिः मनसा परिकल्प्य नोच्यते। अत्र अस्ति व्यवस्था, नाम ऋषीणां वचनानि एव अत्र ज्ञापकभूतानि सन्ति। कथयति किम्? रक्षोहागमलघ्वसन्देहाः प्रयोजनम् खलु? पस्पशान्निके व्याकरणाध्ययनस्य प्रयोजनकथनावसरे ऋषिणा उच्यते, केन ऋषिणा? पतञ्जलि ऋषिणा उच्यते रक्षोहागमलघ्वसन्देहाः प्रयोजनम् इति। एवं खलु? पंचप्रयोजनानि इमानि: रक्षा, ऊहः, आगमः, लघु, असन्देहः इति। तत्र रक्षा च, ऊहश्च, आगमश्च, लघु च, असन्देहश्च। रक्षोहागमलघ्वसन्देहाः इतरेतरयोगद्वन्द्वः। एवं खलु? तत्रापि
तद् कथयनसि व्याख्यातापि इदमेव कथयनसि अथ व्याख्याक्रमानुसारं गच्छामः। पस्पशाह्निकभाष्ये इदं वाक्यं भाष्यस्य प्रथमम् आह्निकम् अर्थात् प्रथमः अध्यायः पस्पशा इत्युच्यते। पस्पशा इत्यस्य अर्थः प्रस्तावना, आरम्भः, उपोद्घातः इति वा। इदं तत्र उक्तं। तत्र कथं रक्षा च ऊहश्च आगमश्च लघु च असन्देहश्च इति द्वन्द्वः पारवल्लिङ्गम् इति पुंस्त्वं परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः इत्यनेन हरि ओम् अनुवर्तयामः। आम्, तत्र पुल्लिङ्गत्वं विधीयते खलु। अतः कः तत्र प्रयोगः प्रयुक्तः तत्र पश्यतु असन्देहः इत्यत्र नाम समग्रे वाक्ये तु द्वन्द्वः अस्ति खलु। नाम रक्षा च ऊहश्च आगमश्च लघु च असन्देहश्च इति द्वन्द्वः तत्र वर्तते समग्रे पदे। परन्तु तत्रापि अवान्तरपदं यद् वर्तते कः किं पदम् असन्देहः तत्र कथयति। अत्र सन्देहाभावः इत्यर्थे असन्देहशब्दस्य असन्देहाः इति प्रयोगात् तत्पुरुषः विज्ञायते। एवं खलु। तत्पुरुषः विज्ञायते। असन्देह किं सन्देहाभावः नाम सन्देहस्य अभावः इत्यर्थे असन्देहशब्दस्य असन्देहाः इति प्रयोगात् नाम असन्देहशब्दस्य तत्र असन्देहाः इति पुल्लिङ्गत्वं प्रयुक्तं भोः। तत् यदि पश्यतु अत्र यदि सन्देहाभावः असन्देहम् इत्येव यदि भवति स्म नाम अव्ययीभाव एव भवति स्म यदि पक्षे विकल्पेन तत्पुरुषो न भवति स्म यदि तर्हि असन्देहम् इति अव्ययीभावस्थस्य अव्ययस्य नपुंसकसंज्ञापि खलु पठिता अस्माभिः। अतः नपुंसकत्वमपि अस्ति एव खलु अस्य। अतः परवल्लिङ्गं स्यात्। परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः नाम द्वन्द्वः प्रकृते वर्तते खलु। अतः समग्रस्य रक्षोहागमलघ्वसन्देहानि इति किमपि स्यात् सन्देहं। परन्तु समाहारे चेत् सन्देहं समाहारे तु नपुंसकत्वमेव भवति परन्तु बहुत्वे अपि सन्देहानि इति वक्तव्यं स्यात् खलु। असन्देहानि रक्षोहागमलघ्वसन्देहानि इति खलु वक्तव्यं स्यात्। तथा न प्रयुक्तं। किं प्रयुक्तम्? असन्देहाः। अर्थोऽपि तत्र स एव कः सन्देहस्य अभावः सन्देहाभावः प्रकृते नाम आरोपितत्वार्थः नास्ति। सा बुद्धिः इदानीं पृष्ठे एव स्थापनीया। प्रकृते अभावार्थः एव अस्ति नाम सन्देहस्य अभावः इत्येव विवक्ष्यते प्रकृते। तथा चेत् कथम् अत्र पुंस्त्वं प्रयुक्तम् तत् कथयति नाम इति प्रयोगात् नाम असन्देहाः इति प्रयोगात् तत्पुरुषः विज्ञायते नाम तत्पुरुषः अत्र वर्तते। अतः प्रकृते असन्देहाः असन्देह इत्यस्मिन् पदे सन्देह इति शब्दः पुल्लिङ्गे अतः असन्देह इति समस्तपदे परवल्लिङ्गतया पुंस्त्वं लभ्यते। अतः असन्देह इत्यस्य समस्तपदस्य पुंस्त्वं भवति। असन्देह इति समस्तपदस्य पुंस्तत्वात् इतोपि यत् रक्षोहागमलघुसन्देह इति इतोपि यत् समस्तपदं वर्तते तस्य समस्तपदस्यापि द्वन्द्वत्वात् पुंस्त्वम् एव भवति इत्यर्थः। एवं खलु। तत्पुरुषः विज्ञायते अव्ययीभावे। किमिति? अव्ययीभावस्तु तथापि न सम्भवासि न तत् विकल्पेन भवति सोऽपि विकल्पेन भवति। श्रूयताम् एकवारम् अग्रे। अव्ययीभावे रक्षोहागमलघ्वसन्देहम् इति स्यात् तत्तु उक्तमेव अधुनैव प्रतिपादितं। नाम यदि अव्ययीभावः स्यात् तर्हि अतः
नाम अभावः इत्यर्थे तत्पुरुषः अपि भवति नाम प्रयोगः दृश्यते ऋषिवचनं दृश्यते ऋषिश्च पतञ्जलिः तेन वचनम् उक्तम् अतः प्रकृते तत्पुरुषः अपि भवितुम् अर्हति। अस्तु एतावता किम् आयातम् एतावता मया या शंका कृता मया नाम पूर्वपक्षिणा या शंका कृता तस्याः तु पूर्णतया परिहारः न जातः अस्ति खलु। एतावता तु इदमेव सिद्धम् अस्ति यत् अभावः इत्यस्मिन् अर्थे तत्पुरुषः ज्ञाप्यते तत्पुरुषः भवितुम् अर्हति इति। परन्तु यद्भवता उक्तं नाम अव्ययीभावेन सह अयं विकल्प्यते विकल्पसिद्धिः कुतः सद्यः एतावत्पर्यन्तं तु नयः प्रसंगे तत्पुरुषः एव सिद्धः वर्तते। अव्ययीभावः अपि भवति इत्यत्र किं प्रमाणम् इत्येतत् कथयति किम् अद्रुतायाम् असंहितमिति मूले पश्यतु अद्रुतायाम् असंहितम् इति कश्चन प्रयोगः तत्र प्रयुक्तः अद्रुतायाम् इति नाम एकं वार्तिकम् इदं वर्तते इति भाष्यवार्तिकप्रयोगात् नाम इति भाष्यवार्तिकप्रयोगात् नाम वार्तिके असंहितम् इति प्रयोगः कृतः तत्र तदेव कथयति अग्रे परस्सन्निकर्षसंहिता इति सूत्रे पठितमिदं वार्तिकम् परस्सन्निकर्षसंहिता इति सूत्रे इदं वार्तिकं पठितमस्ति। तस्य वार्तिकस्य कः अर्थः अथवा किं तस्य वार्तिकस्य उदाहरणं तत्सर्वं चिन्तनाय अधुना न वयं गच्छन्तः स्मः। परन्तु तत्र प्रयुक्तम् एकं पदं तस्य विषये अस्माभिः ज्ञातव्यं वर्तते। किं कथितम् अद्रुतायां वृत्तौ संहिताभावः इत्यर्थः वार्तिकस्य सामान्यः अर्थः तु ज्ञातव्यः अन्यथा प्रकृतिसिद्धान्तावगमने क्लेशः स्यात्। किमुच्यते अद्रुतायां वृत्तौ संहिताभावः इत्यर्थः संहितायाः अभावः भवति इत्यर्थः। तत्र कथयति अत्र अव्ययीभावे सति नाम अव्ययीभावः भवति इत्यर्थः इति कृत्वा असंहितम् इति प्रयोगात् अव्ययीभावे अपि अर्थाभावः नयागम्यः भवति इति विज्ञायते। इदमपि ऋषिवचनमेव। ऋषिः कः अत्र कात्यायनः वार्तिककारवचनं भवति। अथवा इदं वार्तिकं भाष्यवार्तिकं वा अथवा कात्यायनवार्तिकं वा इति द्रष्टव्यं तत्रैव गत्वा भाष्ये यथा भाष्यकारेण उक्तानि अपि वार्तिकानि सन्ति वार्तिककारेण उक्तानि तु सन्ति एव एवं खलु भवतु। परन्तु वार्तिकम् अस्ति चेत् ऋषिणैव उक्तम् इति स्पष्टं पतञ्जलिना वा उक्तं वार्तिककारेण वा उक्तं स्यात् तत्तु भाष्ये एव दृष्ट्वा ज्ञास्यते। तर्हि प्रकृते असंहितं संहितायाः अभावः असंहितम् इति यदि अव्ययीभाव एव न स्यात् तत्पुरुष एव स्यात् तर्हि तु असंहिता इति खलु उच्येत। परन्तु असंहितम् इत्युच्यते तर्हि तेन ज्ञायते यत् प्रकृते नयम् इति अव्ययम् अभावार्थपरकं स्वीकृत्य असंहितम् इति अव्ययं विभक्ति इत्यनेन अव्ययीभावः कृतः अस्ति इति विज्ञायते इति अस्माभिः स्पष्टतया ज्ञायते इत्यर्थः। अन्यथा अग्रे कथयति अन्यथा तत्पुरुषे सति परवल्लिङ्गत्वात् असंहिता इति स्यात् ततश्च नयागम्ये अभावे तत्पुरुषाव्ययीभावयोर्विकल्पः इति स्थितम् एवं खलु। क्वचित् तस्मिन्नेव अभावार्थे असन्देहः इत्यादि प्रयोगः श्रूयते क्वचित् च तस्मिन्नेव अभावार्थे नयः च प्रसंगे असंहितम् इति प्रयोगः दृश्यते। उभयथापि प्रयोगः ऋषीणां दृश्यमानः वर्तते। अतः तेन विज्ञायते निश्चयेन एषा व्यवस्था विकल्पेन प्रवर्तते नाम अव्ययीभावोऽपि भवति पुरुषोऽपि भवति एवं खलु। तेनेति मूले उक्तम्
तेन अनुपलब्धिः अविवादः अविघ्नम् इत्यासिद्धम् इत्यर्थः। एवं खलु? अनुपलब्धिरित्यत्र अविवादः इत्यत्र च तत्पुरुषः। एवं खलु? न उपलब्धिः अनुपलब्धिः, न विवादः अविवादः, अविघ्नम् इत्यत्र अव्ययीभावश्च सिद्ध्यति इत्यर्थः। अविघ्नम् इत्यादौ अव्ययीभावोऽपि सिद्ध्यति इत्यर्थः। एवं खलु? शब्देन्दुशेखरे तु अन्यथा प्रपञ्चितम्। अस्तु, तत्र अन्यथा प्रपञ्चितं स्यात् नाम तत् शब्देन्दुशेखरे एव द्रष्टुं शक्यते। सद्यः तु प्रकृते ग्रन्थकारेण यावदुक्तं यदुक्तं तदस्माभिः अवगतं, तस्य च अस्माभिः व्याख्यानं कृतम्। एवं खलु? तर्हि एतावान् विषयः वर्तते अत्र। उच्यते? कथयतु, पृच्छतु। यत्र नित्यसमासः भवति, कस्य समासः भवति? यथा नित्यसमासः भवति। अहं न श्रोतुं शक्नुवन् अस्मि। यत्र नित्यसमासः एव भवति। यत्र नित्यसमासः एव भवति, कुत्र? कुत्र? उदाहरणं किं वक्तुम् इष्यते भवता? यत्र विग्रहपदं भवति। किं भवति? नित्यसमासः यथा अस्माभिः पठितः। किं भवति? नित्यसमासः पठितः न? अस्तु, नित्यसमासः पठितः। कः नित्यसमासः पठितः? यथा प्रयोगः अस्ति तथैव भविष्यति। यथा प्रयोगः व्यवहारे दृष्टः। भवता वक्तुं किम् इष्यते? गुरुजी अग्रे एव शङ्का का अस्ति? यथा वयं वदामः प्रयोगं दृष्ट्वा व्याकरणं प्रवर्तते। प्रयोगं दृष्ट्वा व्याकरणं प्रवर्तते। अस्तु। आम्, तर्हि यत्र यत्र नित्यसमासः नास्ति तत्र तु प्रयोगं दृष्ट्वा तु न प्रवर्तते। तत्र तु यथा अत्र नयः विवक्षा जाता तर्हि नयः कृतः। यदि अव्ययीभावस्य विवक्षा जाता तर्हि अव्ययीभावः। प्रकृते नित्यानित्यप्रसङ्गः नास्ति खलु? नै इत्यनेन नित्यसमासः एव भवति इति अस्ति वा? तत्पुरुषसन्दर्भे। एवं खलु? आम्, सः तु नित्यसमासः एव, अव्ययीभावः यदि। अत एव अश्वपदविग्रहः क्रियते किल, संहितायाः अभावः इति। तर्हि न अव्ययीभावपक्षे नित्यत्वं, तत्पुरुषपक्षे विकल्पः प्रकृते। एवं खलु? तत्पुरुषे भवान् न संहिता अथवा न सन्देहः इत्यपि प्रयोक्तुं शक्नोति। अव्ययीभावः कर्तव्यश्चेत् संहितायाः अभावः इत्येव वक्तव्यम्। तत्र नै संहिता इति वक्तुं न शक्यते, विच्छिद्य वक्तुं न शक्यते। एवं खलु? एवमस्ति। अर्थाभावे अव्ययीभावः अपि नित्यः एव खलु? इत्येव खलु प्रतिपादितमस्ति अस्माभिः। अतः एव तस्य अश्वपदविग्रहत्वं भवति। अश्वपदविग्रहत्वं नित्यसमासलक्षणं, स्वपदविग्रहः अनित्यसमासलक्षणं। यथा राज्ञः पुरुषः स्वपदविग्रहः अस्ति, अतः समासाभावोऽपि प्रयोक्तुं शक्यते। राजपुरुषः इति समस्तपदं तु प्रयुज्यते एव। अतः अव्ययीभावविवक्षा यत्र प्रकृते इति नयः सन्दर्भे तत्र नित्यसमासः, तत्पुरुषविवक्षा यत्र तत्र सः अनित्यसमासः, नाम विकल्पेन, नाम पक्षे वाक्यमपि भवति समासोऽपि भवति इत्यर्थः। न संहिता इत्यपि वक्तुं शक्यते, परन्तु यत्र तु अव्ययीभावः तत्र असंहितम् इत्येव वक्तव्यम्। एवं खलु?
निर्मक्षिकम् इत्यादिषु निर्मक्षिकम् अथवा निर्मक्षिका इति समासाभावः प्रयोक्तुं न शक्यते। निर्मक्षिका कुतः नित्यसमासः सः। अथवा निः मक्षिका इति प्रयोक्तुं न शक्यते, विच्छिद्य वक्तुं न शक्यते। एवं किल? किमपि यद्भवता ज्ञातुम् इष्टं तद् परिहृतं वा न वा? स्पष्टं। तर्हि स्पष्टं चेत् अग्रे गच्छामः। तत्र वार्तिकम् अस्ति, किमुच्यते? नयो नलोपस्निक्षेपे नयो नलोपस्निक्षेपे नलोपस्निक्षेपे नयः षष्ठ्यन्तं पदं, नलोपः प्रथमान्तं पदं, तिङि सप्तम्यन्तं पदं, क्षेपे सप्तम्यन्तं पदम्। किं कथ्यते? नयः नकारस्य लोपः भवति। कदा? तिङि कथयति, एषः अपि सूत्रार्थं कथयति। नयः नकारस्य लोपः स्यात् तिङि नाम तिङन्तं यदा परे भवति प्रत्ययग्रहणे तदन्ताः ग्राह्याः इति कृत्वा प्रकृते तिङ् इत्यनेन तिङन्तग्रहणम्। नयः नकारस्य लोपः स्यात् ति परे नाम तिङ् यदा परे भवति तदा निन्दायाम् इति वक्तव्यम् इत्यर्थः। नयः नकारस्य लोपः तदा अपि भवति यदा तिङ् परे भवति। एवं खलु? उदाहरणम् अपचसितं जाल्म। जाल्म नाम धूर्त दुष्ट। त्वम् अपचसि, अत्र गर्ह निन्दा वर्तते, क्षेपः वर्तते। कः अर्थः? कुत्सितं पचसि इत्यर्थः। नाम तव त्वया पक्वं भोक्तुमेव न शक्यते, तथा दुष्टं पचसि। किमपि कटु अधिकं स्थापयति, लवणम् अधिकं स्थापयति, अतः पाकक्रियां न वेत्सि। अत्र क्षेपः अस्ति, निन्दा अस्ति तस्य, कस्य? पाचकस्य। कथयति अत्र अ इति भिन्नं पदं न, अत्र भिन्नमेव अस्ति। कुतः? तिङन्तेन समासाभावात्। तिङन्तेन तु समासो न भवति, अतः अ इति भिन्नमेव। वार्तिकमिदं प्रसङ्गादुपन्यस्तं नाम नलोपो नयः इत्यस्य प्रसङ्गः अस्ति, अतः प्रसङ्गादत्र उपन्यस्तम् इत्यर्थः। एवं किल? नञ् समानार्थकेन अ इति अव्ययेन अपि सिद्धम् इदम् इति वार्तिकं विफलम् एव। भोः, नञ् समासार्थकम् एकम् अव्ययम् अस्ति अ, नञ् समानार्थकम् एकम् अव्ययम् अस्ति अ। नयः यः अर्थः निषेधादिः तस्मिन् अर्थे अ इत्यपि एकम् अव्ययं वर्तते। अतः स एव स्वीक्रियताम्। किमर्थमिदं वार्तिकम्? अतः अस्य वार्तिकस्य अपेक्षा नास्ति इति कथयति। केचित्तु अस्मादेव वार्तिकात् नाम इदं वार्तिकं वार्तिककारेण आरब्धम् इति कृत्वा अव्ययेषु अ इत्यस्य पाठः अप्रामाणिक इत्याहुः। अ इत्यपि निषेधवाचकं किमपि अव्ययं वर्तते, अतः अव्ययेषु तस्य पाठः अस्ति इति अप्रामाणिकं नाम तन्न मन्तव्यं, तत्र प्रमाणं नास्ति। अस्ति चेदपि तत् प्रक्षेपादिकम् अस्ति इति केचन वदन्ति, एतद्वार्तिकप्रामाण्यं पुरस्कृत्य। अस्तु, केचन वदन्ति चेत् तेषाम् अर्थः, तेषां विचारः अस्माभिः श्रूयते। सिद्धान्तस्तु स एव गृह्यते यः गृह्यते। एवं खलु? अतः अपचसितं जालमः इत्यादयः अपि प्रयोगाः सन्ति भोः इति। तत्र अ इत्यस्य तु प्राक् प्रयोगः इत्येव चिन्तनीयं। नाम तत्तेन तिङि परे सः प्रयुक्तः तावदेव, तत्र समासः अस्ति इति तु न शङ्कनीयम्। एतत् तिङन्तेन समासो न भवति इति। तर्हि पृथक्तया पृथक्तया लेखितुं शक्यते, क्लेशो नास्ति।
अपच्छति शान्तमपि यत्र लिखितं तथापि। एतावान् विषयः स्पष्टः। आमाम्। अत्र सन्ति अन्येपि विचाराः, ते विचाराः इदानीं कर्तव्याः सन्ति। एतावता तदेव अस्माकम् इदमेव सूत्रं प्रचलति वस्तुतः। कः किं न लोपो तस्मान्नुडचि इति प्रचलति। तत्र प्रसङ्गवशात् न लोपो नयः इत्यपि उक्तं, परन्तु इदानीं नयः इत्यस्मिन् विषये इतोपि अत्र विचारणीयम् अस्ति। कथयति व्याख्याता। ननु नैकदः इत्यत्रापि न एकदः नैकदः इत्युच्यते खलु। नै समासे न लोपो नयः इति नकारस्य लोपे एवं खलु। तस्मान्नुडचि इति नुटि अनेकदः इत्येव स्यात् खलु। कथं तर्हि नैकदः इति स्यात्, परन्तु प्रयोगस्तु नैकदः इत्यपि श्रूयते। अनेकदः इत्यस्य यः अर्थः तस्मिन्नेव अर्थे नैकदः इत्यपि खलु श्रूयते। तर्हि अनेकदः इत्येव स्यात्, नैकदः इति न स्यात्। अतः इति शङ्कां पुरस्कृत्य कथयति। किं कथयति? नैकदः इत्यादौ मूले कथयति। नैकदः इत्यादौ तु न शब्देन सह सुपा इति समासः। न तत्र नै इति अव्ययम् अस्ति अथवा नै इति अस्ति इति न शङ्कनीयम्। ञित् नै अस्ति इति न शङ्कनीयम्। नयः अर्थे इतोपि अन्यः एकः शब्दः वर्तते न इति। न इति निषेधवाचकः भिन्नः, नै इति भिन्नः। यद्यपि नयः अपि न इत्येव अवशिष्यते, परन्तु तस्य ञित् करणस्य प्रयोजनमस्ति। तत्पुरुषसमासादि प्रयोजनं तत्र वर्तते। परन्तु यः भिन्नः न इति शब्दः वर्तते, यः नै भिन्नः वर्तते, यः ञित् नास्ति, सः शब्दः यदि स्वीक्रियेत तर्हि तत्र न लोपस्य प्राप्तिः न भवति। कुतः? तस्य अञित्वात्। तस्य अञित्वं वर्तते, ञित्वं नास्ति इति। न लोपो नयस्तु नयः प्रसङ्गे एव प्रवर्तते। अयं नय एव न इति कृत्वा न लोपो नयः अपि प्रवृत्तिः अत्र न भवति। न लोपो नयः इत्यस्यापि प्रवृत्तिः अत्र न भवति। अतः न शब्देन सह सुपा इति समासः। तर्हि कथं समासः कर्तव्यः इति सुपा केवलसमासः वक्तव्यः। समाप्तं। केवलसमासः नैकदः इत्यस्य केवलसमासः। सुप्सुपा सः सुपा। यथा न शब्दः अव्ययं पदमस्ति न इति। अस्तु। समासः अव्ययेन न शब्दः इत्युक्तं। न इति अव्ययं यदि अस्ति, अव्ययं तु अस्ति एव। अव्ययं तु अस्ति। तर्हि किं विवक्ष्यते भवति? समासः न जायते कथं। सुपा इत्यनेन केवलसमासः अव्ययस्यापि भवति। कुतो न भवति? अव्ययीभावे अव्ययैः सह एव समासः कृतः खलु अव्ययं विभक्ति इत्यत्र। तत्पुरुषोऽपि भवति। न केवलसमासोऽपि भवति, तत्पुरुषः अपि भवति। नै नै अधुनैव अनश्वः अब्राह्मणः इत्यत्र तत्पुरुषः पठितः एव। अतः तत्पुरुषे अव्ययेन न समस्यते इति नास्ति खलु। एवमस्ति। यथा नेके जनाः इति वदन्ति। नेके जनाः इति तु क्षन्तव्यं। नेके जनाः इत्यत्र तु एकशब्दः अन्यार्थे स्वीकृतः यदि सिद्ध्यति। नैके जनाः, नेके नैके जनाः नैके अस्ति। एवं खलु। आमाम्, अन्यार्थे अस्ति। अतः अत्र केवलसमासः भवति। किं कथयति? एतदर्थमेव नै इति सूत्रे न लोपो नयः इति सूत्रे च
ण्यकारानुबन्धग्रहणम् इति भावः। नाम नैकधा इत्यादि प्रयोगाः, नाम तत्र किम् नैकधा इत्यादयः अपि प्रयोगाः सिद्ध्येयुः यदि न इत्येव स्यात्, नै इति न स्यात्, तर्हि तत्र नै इति ञकारानुबन्धः ग्रहणं न कुर्यात्, परन्तु नै इति तत्र इञित्करणस्य प्रयोजनम् अस्ति। एतदर्थमेव, एतदर्थं नाम किं निमित्तं नाम तदेव न लोपो नयः इति कार्यं भवेत्, तस्मान्नुडचि इति कार्यं भवेत्। नैकधः इत्यत्र तु न भवति, कुतः यतः तत्र न भिन्नः वर्तते। आम्, यदि अत्र नयं स्वीकुर्मः तर्हि अनेकधः इत्यपि क्लेशो नास्ति। तर्हि न लोपः भविष्यति, अजादिपरकत्वात् नुडपि भविष्यति, नैकधः इत्यपि सेत्स्यति इत्यर्थः। स्पष्टं विज्ञायते किल, ज्ञायते किल। एवं एकधा इति पदमस्ति न, एकधा इति, तत्र धा प्रत्ययः यथा अस्ति, तर्हि एकधा तर्हि किं एकधा इति स्त्रीलिङ्गे अपि नपुंसके अपि तथैव। नपुंसकलिङ्गे कथम्? एकधः इति अव्ययं भवति, तद्धितेषु स्पष्टी भविष्यति। संख्याया विधार्थे धा इति सूत्रं पठतु। आम्, धा इति सूत्रं पश्यतु, अव्ययमेव अस्ति। तत्सूत्रं पश्यतु, तद्धितश्चासर्विभक्ति इत्यपि पश्यतु, अन्यथा विस्तरेण स्पष्टता तद्धितप्रकरणे भविष्यति। एवं खलु। तर्हि एतावान् विषयः स्पष्टो वा? ओम स्पष्टः। अग्रे अस्ति सूत्रं, तत्सूत्रं वयं श्वः पठिष्यामः। अद्य मम किञ्चित् एक्साम् ड्यूटी अस्ति, किञ्चित् कार्याणि झटिति साधनीयानि, अतः 15 निमेषेभ्यः पूर्वमेव त्यज्यते, अथवा सायङ्काले समयः लभ्यते इति पश्यामः। तर्हि श्वः तद् जियो इत्यादिकं भवतः सम्यक् चार्ज् कृत्वा स्थाप्यते। अस्तु, तर्हि दूरवाणीयन्त्रं पश्यतु। भवतु मङ्गलं। मुनित्रयं नमस्कृत्य परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। शुभदिनम्।